नमस्ते प्रिय प्रेक्षकः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। आन्ध्रप्रदेशराज्यस्य व्योमयानमेखलायां नवचरित्रं विलम्बनं कृत्वा भोगापुरदेशे अल्लूरी सीतारामराजु अन्ताराष्ट्रविमानपत्तनं प्रधानमन्त्री श्री नरेन्द्रमोदी महोदयः भारतराष्ट्राय समर्पयत्। विजयनगरमण्डले 5,000 कोटी रूप्यकाणि व्ययीकृत्य निर्मितमिदं विमानपत्तनं प्रतिवर्षं 60,00,000 कोटी यात्रिकान् वोढुं पर्याप्तं भवति। भाविनि च 40 कोटी यात्रिकान् वोढुं पर्याप्तरूपवत् सघट्टं विकासयितुमेव आन्ध्रसर्वकारः पद्धतिम् आविष्करोति इति मुख्यमन्त्री श्री चन्द्रबाबु नायडू प्रस्तौत्। पद्धतिद्वारा आन्ध्रप्रदेशराज्यस्य उत्तरदेशस्य प्रधानवित्तयात्राकेन्द्ररूपेण विमानपत्तनं वर्तिष्यति इति सः प्रस्तावयति स्म। कावेरी नदीजलविषये तमिळ्नाडु-कर्णाटकराज्ययोः मिथः सञ्जाते सङ्घर्षपश्चात्तले परस्परभाषणार्थं कर्णाटकराज्यम् आगच्छन्तं तमिळ्नाडुराज्यमुख्यमन्त्रिणं श्री जोसेफ् विजय् महोदयं बेङ्गलूरु विमानपत्तने निरक्ष्यति इति कन्नडसङ्घटनप्रतिनिधीनां भीषणपश्चात्तले उभयोः राज्ययोः मुख्यमन्त्रिणोः मिथः सन्दर्शनं स्थगयित्वा कर्णाटकमुख्यमन्त्री श्री डी.के. शिवकुमार महोदयः ऑगस्ट मासस्य 3 दिने एव अनयोः मिथः सन्दर्शनं प्रख्यापितवान् अस्ति। नदीजलव्यवहारविषये ऑगस्ट मासस्य 13 दिने विविधकर्णाटकसङ्घाः राज्यबन्धनार्थम् आह्वानं कृतवन्तः सन्ति। तद्दिने प्रभाते 6 होरा समयम् आरभ्य सायङ्काले 6 होरा समयं यावदेव राज्यबन्धनं प्रख्यापितम् अस्ति। आगामिनि 15 दिनाभ्यन्तरे कावेरीनद्याः 500-300 क्यूसेक्स् जलं तमिळ्नाडुराज्याय प्रदातुं कावेरी जलनियन्त्रणसमित्या निर्णयः कृतः अस्ति। कर्णाटकराज्यं एनं निर्णयं सुशक्तं विरुध्य कावेरी जलसङ्घं प्रति समुपगतवान् च। ऑगस्ट मासे 2 दिने मुख्यमन्त्री श्री डी.के. शिवकुमार महोदयः सर्वकक्षि अधिवेशनं कृतवान् अस्ति। धन्यवादः।